सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मार्गोपदेशः। मगधस्य राजधान्यां राजगृहे कस्मिंश्चित् विहारभवने प्रतिदिनं भगवतः बुद्धस्य प्रवचनं प्रचलति स्म। वाणिज्योद्देशेन वैशालीतः राजगृहम् आगतः कश्चन वाणी कदाचित् बुद्धस्य प्रवचनं श्रोतुं गतः। बुद्धस्य उपदेशाः तस्मै अरोचन्त। कानिचन दिनानि सः तत् प्रवचनम् अशृणोत्। कदाचित् तस्य मनसि प्रश्नः उत्पन्नः। प्रतिदिनं एषः तु निर्वाणप्राप्तिविषये वदति, किन्तु एतस्य श्रोतृषु कति जनाः निर्वाणमार्गानुयायिनः स्युः इति। अतः बुद्धम् एकान्ते दृष्ट्वा तस्य पुरतः स्वसमस्यां निवेदितवान्। तदा बुद्धः अवदत्, उपदेशः मम कर्तव्यं, तदहं श्रद्धया करोमि। निर्वाणस्य प्राप्तिः अप्राप्तिः वा ततस्य प्रयत्नं विकासं च अवलम्बते। यदि कोऽपि निर्वाणं प्राप्तुमेव न शक्नुयात् तर्हि भवतः उपदेशः व्यर्थः ननु भवेत्, अवदत् वाणिक्। बुद्धः एतस्य उत्तरम् अवदन् मन्दहासं प्रकटयन् अपृच्छत्, भवान् कश्चन वाणिक् इव भाति, किं नगरीयः भवान्? अहमस्मि वैशालीयः, वाणिज्यं मम वृत्तिः। वैशाली परमसुन्दरं नगरम् इति श्रुतं मया। आम्, तादृशं नगरं प्रायः अन्यत् नास्ति। विशालाः राजवीथ्यः, उन्नतानि भवनानि, सुसंस्कृताः जनाः, उद्यानसरोवरादिभिः वर्धितशोभा नगरी सा। बुद्धः मध्ये अपृच्छत्, तत् नगरं प्रति कथं गन्तव्यम्? तत्तु किञ्चित् क्लेशाय। सुदूरमार्गः क्रमणीयः, पर्वताः आरोढव्याः, नद्यः तरणीयाः, घातेषु सञ्चरणीयम्। वैशालीं प्रति कथं गन्तव्यम् इति यदि कश्चित् पृच्छेत् तर्हि भवान् किं कुर्यात्? अवश्यं मार्गं विवृणुयाम्, यतः मन्नगरं खलु तत्। मार्गप्रष्टारः ते सर्वे तत् नगरं किं गच्छेयुः एव? न, विरलाः एव गच्छेयुः, यतः महान् धनव्ययः वोढव्यः, अपारः श्रमः च करणीयः भवति तत्र गमनाय। तत्कर्तुं सर्वे सज्जाः न भवेयुः ननु। तथापि यः पृच्छेत् तम् उद्दिश्य भवान् मार्गनिर्देशं तु कुर्यात् एव। आम्, तत्तु क्रियेत एव। मम नगराय तावत्तु अवश्यं क्रियेत मया। भवता यथा क्रियते तथैव क्रियते मया अपि। निर्वाणं मया द्रष्टुं किञ्चन सुन्दरं नगरं, तत्प्रतिगमने ये उत्सुकाः स्युः तान् सर्वान् अपि अहं गमनमार्गम् उपदिशेयम् एव। गमनम् आगमनं वा ततस्य संकल्पानुगुणं भवेत् इति अवदत् बुद्धः।